रहोमित्येव विवाह भवानी। महाकाली महालक्ष्मी महासरस्वती रूपा जय भपाय। बोला आनंद हरी बोला। ओम ऋषिर्वाच। ओम दण्डे च निहते दैत्ये मुण्डे च विनिपातिते पौलेषु च सन्नेषु खेतेषु सुरेश्वरा। ओम ततकोपराधीन चेताशुम्भ प्रतापवान् उद्योगं सर्वसैन्यानां दैत्यानामादिदेश। ओम अद्य सर्वबले दैत्या षट्सिद्धिरुदायुधा कम्बुनां चतुरसिद्धि नृत्यन्तु सबलैर्भूताम्। ओम कोटिवीर्याणि 50 सुराणां कुलानि वै शतं कुलानि दम्राणां निर्गच्छन्तु ममाज्ञया। ओम कालका दौर्गामूर्त्या कालिकेयास्तथा युद्धाय सज्जा नित्यान्तो आज्ञया त्वरिता मम। ओम।